एतते रुद्रा वसन्तेन परो मूजवतोतिः अवतत्धन्वा पिनाकावशः कृतवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कस्यवस्यत्रायुखं मा च देवे क्षुद्रायुखं तन्नो असुद्रायुखं मा शिवो नाम शिशुदितिस्ते पिता नमस्ते अस्तु मामाहिगुंसेः निवृत्त्याम्यायुखेनाद्याय प्रजननाय राय सुपोखाय सुप्रजास्ताय सुवीर्याय हरिः ॐ मां ॐ उग्रश्च भीमश्च धान्तस्तधुनि च सह च विगवच विक्षिपः स्वाहा अग्निगुं हृदये नसनिगुं हृदय ग्रीण पशुपतिं कृत हृदयेन भवञ्चिग्नं सर्वामतस्य नाभ्यामीशानं मन्युन्नामहादेवमन्दः पार्श्वेनो ग्रन्देवं मनुष्यनभ्यसिचानोः सिंहिनी कोशाभ्यां उग्रल्लोहितेन मित्रगुं सौरवृतेन्दौरवृतेन्नेन्द्रं दौरवृतेन्नेन्द्रं प्रकृतेन मरुतो बलेन सद्गन् प्रमुदा भवस्य कण्ठगुंर्ष्यान्तः पार्श्वे महादेवस्य सुशवस्य वनुष्ठुः पशुपते पुरी तदा हरिः ॐ मा ॐ भुः ॐ भुवः ॐ स्वः ॐ स्वः ॐ भुवः ॐ भुः हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे दीति च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे सुश्च मे जनेन गलवान्दं प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आदित्यं च मे वक्श्च मे मनश्च मे चक्षुश्च मे श्रोतं च मे चक्षुश्च मे बलं च मे जनेन कलवान्दं ऊजश्च म सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अग्न्यानि च मे स्तनि च मे परगुंखी च मे शरीराणि च मयाश्च मे जराश्च मे जनेन कल्पान्तं ज्येष्ठं च म आधिपत्यं च मे मनुश्च मे भमश्च मे भमश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे बार्घमा च मे दार्घमा च मे वृद्धं च मे वृद्धश्च मे जनेन कल्पान्तं सत्यं च मे श्रद्धं च मे जगच्च मे धनश्च मे विषमं च मे महश्च मे सविश्च मे जातं च मे सुश्च मे प्रसूश्च मे शिरं च मे लयश्च मे जनेन कल्पान्तं मारितं च मे मृतं च मे यक्ष्मं च मे नमयश्च मे जीवात् च मे दीर्घायुतं च मे नमित्रं च मे भयं च मे सुखं च मे सुखाश्च मे सुदिनं च मे जननेन कल्पान्तां मा जनता च मे धरत च मे क्षेम च मे धृतिश्च मे विश्वश्च मे महश्च मे सविश्च मे जातं च मे सुश्च मे प्रसूश्च मे शिरं च मे लयश्च मे जननेन कल्पान्तां मा जनता च मे धरत च मे धृतिश्च मे विश्वं च मे महश्च मे सविश्च मे जातं च मे सुश्च मे प्रसूश्च मे शिरं च मे लयश्च मे जनेन कल्पान्तां सञ्च मे मयश्च मे प्रियं च मे नुकाम च मे काम च मे सोमन च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जनेन कल्पान्तां ऊर्क च मे सुनृता च मे पयाश्च मे रसाश्च मे घृतं च मे मधुश्च मे सगति च मे सपतिश्च मे किष्टिश्च मे वृष्टिश्च मे जैत्यं च औषधियं च मे जनेन कल्पान्तां रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुश्च मे प्रभुं च मे पूर्णं च मे पूर्तरं च मे कुय्यं च मे क्षितं च मे अन्नं च मे च मे जनेन कल्पान्तां वितं च मे वेदं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपत्यं च मे हृदिश्च मे हृदिश्च मे कल्पतिश्च मे कल्पतिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पान्तां मा बृहयाश्च मे यावाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे डावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसुराश्च मे जनेन कल्पान्तां मा असमा च मे मृत्तिका च मे गिरयश्च मे प्रवताश्च मे सिकताश्च मे वनस्पत्यं च मे हिरण्यं च मे श्यामं च मे लोहं च मे सीसं च मे त्रिपुं च मे जनेन कल्पान्तां मा अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपस्याश्च मे कृष्टपस्याश्च मे ग्राम्याश्च मे पशवा अरण्याश्च मे वितं च मे वितिश्च मे भूतं च मे भूतिश्च मे जनेन कल्पान्तां मा अग्निश्च मे ॐ वसुश्च मे वसुतश्च मे कर्म च मे शक्तिश्च अर्थ च म एमा च मे। नित्या च मे गतिश्च मे जननेन गर्भान्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जननेन गर्भान्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जननेन गर्भान्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जननेन कल्पान्तां मा पृथिवी च म इन्द्रश्च मे अन्तरिक्ष च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जननेन कल्पान्तां मा सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे वसश्च मे जननेन कल्पान्तां मा सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जननेन कल्पान्तां मा ओम ऊर्क च मे सुनृता च मे पया च मे रसा च मे गदश्च मे मधु च मे सगतिश्च मे सपतिश्च मे वृष्टिश्च मे जैत्र्यं च म औषधियं च मे जननेन गर्भान्तां मा मे पुष्टं च मे पुष्टिश्च मे विभुश्च मे प्रभुञ्च मे पूर्णं च मे पूर्तरं च मे कुय्यं च मे क्षितं च मे अन्नं च मे चक्षु च मे जननेन गर्भान्तां मा वितं च मे वेतं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपत्यं च मा रिधिश्च मे कल्पतिश्च मे मतिश्च मे सुमतिश्च मे जननेन कल्पान्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे जननेन गर्भान्तां मा इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जननेन गर्भान्तां मा पृथिवी च म इन्द्रश्च मे अन्तरिक्ष च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जननेन कल्पान्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जननेन कल्पान्तां मा अगुंसुश्च मे रश्मिश्च मे दाभ्याश्च मे अधिपतिश्च मे उपागुंसुश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायुभ्याश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रत्प्रधानश्च मे शुक्रश्च मे मन्थिश्च मे जननेन कल्पान्तां मा अग्न्याश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्न्याश्च मे महावैश्वदेवश्च मे मर्तीयश्च मे निष्कल्लवाश्च मे सवित्राश्च मे सारस्वत्यश्च मे पत्नीवादश्च मे हर्योजनश्च मे जननेन कल्पान्तां मा शुश्च मे तस्माच्च मे वायव्याञ्च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणिश्च मे पूतभृतं च म आधिवनीयश्च मे वृद्धिश्च मे स्वगाकारश्च मे जननेन कल्पान्तां मा अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे सुमेधश्च मे पृथिवीश्च मे द्युतिश्च मे द्यौश्च मे अङ्गुलयः सक्रियो दिशश्च मे जननेन कल्पान्तां मा व्रतञ्च मा व्रतश्च मे तपश्च मे संवत्सरे अहोरात्रे उर्वशी बृहद्दतन्तरिश्च मे जननेन कल्पान्तां मा एकश्च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे नवविंशति च मे एकत्रिंशत् च मे खत्रिंशत् च मे जननेन कल्पान्तां मा त्रिविश्च मे द्वितीयवाच च मे द्वितीयो हि च मे जननेन कल्पान्तां मा खष्टश्च मे खष्टो हि च उक्षाश्च मे रघवाश्च मे जनेन कल्पान्तां मा। चतुश्चमिष्टुश्चमिष्टुश्चमे द्वादशमे द्वादशमे खूटश्चमे खूटश्चमे विगुंसतिश्चमे विगुंसतिश्चमे चतुर्विगुंसतिश्चमे चतुर्विगुंसतिश्चमे अष्टाविगुंसतिश्चमे अष्टाविगुंसतिश्चमे द्वात्रिविगुंसचमे द्वात्रिगुंसचमे खस्त्रिगुंसचमे खस्त्रिगुंसचमे चत्वारिगुंसचमे चत्वारिगुंसचमे चतुश्चत्वारिगुंसचमे चतुश्चत्वारिगुंसचमे अष्टाचत्वारिगुंसचमे जनेन गलभान्तां मातृविश्चमे त्रिविश्चमे द्वितीयवाचमे द्वितीयो हि च मे पञ्चविश्चमे पञ्चविश्चमे त्रिवशाचमे त्रिवाचमे त्रियो हि च मे जनेन कल्पान्तां खचवाचमे खटो हि च मे क्षाचमे रङ्गभाचमे रङ्गवाचमे धेनुचमे जनेन कल्पान्तां वाजाय स्वाहा प्रसवाय स्वाहा पीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हरपतये स्वाहा हिन्मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा वैनगुंस्याय अन्त्यानाय स्वाहा अन्त्यानाय भुवनाय स्वाहा भुवनस्पतये स्वाहा आधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राजन्तश्च मन ऊर्जे विचित्त प्रजानां ताधिपत्याय आयुजनेन गलवान्तां प्राणोजनेन गलवान्तां चक्षुजनेन गलवान्तां क्रोधं जिग्नेन गलवान्तां भग्जिग्नेन गलवान्तां मनोजिग्नेन गलवान्तां ब्रह्माजिग्नेन गलवान्तां ज्योतिर्जिग्नेन गलवान्तां कुंसजिग्नेन गलवान्तां पृषुजनेन गलवान्तां जिज्ञोजनेन गलवान्तां अस्मोचरुचरिकचा बृहत्तदन्तरं च स्वदेव अगन्मामृत अभुं प्रजापतेः प्रजा अभुं पेच स्वाहा हरिः ॐ मारुचम्बाचं प्रपद्ये मनोजजुः प्रपद्ये श्याम प्राणं प्रपद्ये चक्षुः श्रोतं प्रपद्ये वागोजः सहोजो मयि प्राणापानो यन्मे छिद्रं चक्षुस्तहितस्य मनसो भद्रणं बृहस्पतिर्मे दधातु सन्नो भवत भुवनस्य चस्पतिः कया निद्रा अभूदूति सदा वृथा सखा कया सचिष्टया वृथा कथयो सद्यो मदानाङ्गो सौमदन्तसः दृणादि चारुजे वसु अभिखुड़ा सखीनामविता जगणामासतं भूयस्त्वभिः कयत्पन्ना उद्या विप्रमन्दसे बृखन्ना कया स्तोतृभ्य अभर इन्द्रो विशुष्य राजति सन्नो अस्तु द्विपदे सञ्चत्पदे सन्नो मित्रः सम्परुणः सन्नो भवति जाम सन्न इन्द्रो बृहस्पतिः सन्नो विशुरुक्रमः सन्नो पाता पवता सन्नतपातसूर्यः सन्नः कनिक्रन्ददेवः पर्जन्यो अभिप्रकतु फलवत्यो अहानि सम्भवन्तु नः सगुं रात्रिः प्रतधीयतां मा सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुण रातहभ्यः सन्न इन्द्रापूखाळा वाजसातो समिन्द्रा सोम सुबिता संजोः सन्नो देवीरभिष्टे आपो भवन्तु पीतये संयोरभिस्रवन्तु नः स्योना पृथिवीनो भवानि शरान्निवेशनि जक्षानः शर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसि जिह्वः शिवतमोरसतस्य भाजयते हनः उस्तेरेव मातरः तस्मा अरङ्गमामवो शिषयाय जिन्वथे आपो जन यथा च नः द्यौः शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्सर्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते त्रिगुं महामिति शमचक्षु सर्वाणि भूतानि समीक्षतां मान्तिश्चक्षु सर्वाणि भूतानि समीक्षे मितश्चक्षुषा समीक्षामहे धृते त्रिगुं महाजोक्षे संदृशे जिव्यासं जोक्षे संदृशे जिव्यासं नमस्ते हर्षे सूचिके नमस्ते स्ताचिके नास्ते स्मत्पन्तु हेतयः पावको अस्मि भगुंसि भव नमस्ते अस्तु विद्युते नमस्ते अस्तयत्नवे नमस्ते भगवन्यतः स्वासमीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्र आन आप औखदयः सन्द्रुम्या सन्तजोऽस्मान् च वयं स्मः तच्छ्रुदेव हितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं श्याम शरदः शतं पब्रवाम शरदः शतं दीनाः श्याम शरदः शतं भूयाश्च शरदा शतात हरिः ओम्। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओकधीकु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु महजाम्मा ॐ विष्णोर्राचमस्य विशोः स्पस्तेस्थो विशोः सूचस्य विशो ध्रुवोऽसि वैश्रवामसि विशुद्धे तव अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो। देवता रुद्रा देवता द्व्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिरिन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ भवे भवे नादि भवे भविष्य मां भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतात्मनाय नमो मनोनमनाय नमः। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अतरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशाना सर्वविद्यानां सदा सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे सुसदा शिवो मा ओं शिवो नामाशिस्ते पिता नमस्ते अस्तु मामाहि पुंसेः निवर्त्याम्यायुखे नाद्याय प्रजन्नाय राजपोखाय सुप्रजास्त्वाय सुवीर्याय विष्मानि देव सवितुदुरितानि परासुव यद्वदनं तन्नयासु देवौ शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदया शान्तिः वनस्पतया शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानां गुं रसो यस्सां सर्वेषां मयमनमेतद्वेदानां गुणसेनापि किञ्चति। हरिः ओं शान्तिः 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 सुशान्तिर्भवतु सर्वाहरिष्टशान्तिर्भवतु। यदक्षप्रभ्रष्टा मात्रा हीनं चेद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन रुद्राभिषेक कर्मणः श्री भवानी शंकर महारुद्रः प्रियतां नमः। ओम शाम्ब सदाशिव अर्पणमस्तु। मैं कैसे तुम्हारी शरण छोड़ दूं। ओम नमः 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 शिवाय। काल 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 भैरव काल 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 भैरव भैरव भजे। ओम नमः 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 शिवाय। काल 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 भैरव काल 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 भैरव भैरव भजे भैरव भजे। ओम नमः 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 शिवाय। काल काल समराजमितिजनानां पात्रं जनयन्तु देवाः शिखाय भुज। ॐ वर्माणि ते वर्मणाचादयामि सोमस्त्वा राजामृतेनानुस्तां माउरोर्वरीयो वरुणे कृणोतु जन्तं त्वानुदेवामदन्तु कवचाय हुम। ओम विश्वतक्षरुत विश्वदो मुखो विश्वदो बाहुरुत विश्वपाद सम्बाहुव्यं धमति सम्पात्रेर्द्यावा भूमि जनयन्तु देव एकाः नेत्रत्राभच। ॐ मानसोक्यत्तनय मान आयुष्यमानो गोघुमानो स्वेगोरीरिघामानो वेरानुभामिनो वधिरभिस्वन्तस्तामितवाहवामहे अस्त्राय फट अध्यानम्। ॐ गंग।